अनंत धर्मणस्तत्वं पश्यन्ति प्रत्यगात्मनः अनेकांतमयी मूर्ति नित्यमेव प्रकाशिताम् अम्मो मंगलमुक्किट्टम् अहिंसा संजमोतवो देवावीतं नमस्सन्ति यस्य धम्बे सयाम। आदरणीयाः अध्यक्ष महाभागः कुलपतिवर्याः तथा च मंचे समुपस्थिताः अन्ये विद्वांसः अस्माकं सम्मुखे विराजमानाः विश्वविद्यालयत्रयस्य सर्वे विद्वांसः छात्राः छात्राश्च अद्य सत्रेऽस्मिन् भारतीयज्ञानपरम्परायाः विशिष्टचिन्तनं भविष्यति। भारतीयज्ञानपरम्परायाः विकासे जैनाचार्याणां किम् अवदानम् इति विषयोपरि किञ्चित् अहं वच्मि। मम शोधपत्रं तु बहु विस्तृतम् अस्ति, किन्तु संयोजक महोदयेन सूचितं यत् कालाभावः वर्तते, अतः संक्षेपेण किञ्चित् अहम् अत्र निवेदयामि। जैनपरम्परायाः वैशिष्ट्यं तस्याः समृद्धे साहित्ये विशेषतः प्रतिबिम्बं भवति। श्रुतं ज्ञानस्य मूलम् इति भारतीयपरम्परायां यथा ज्ञानस्य संरक्षणं महत्वपूर्णं मन्यन्ते, तथैव जैनपरम्परायामपि श्रुतज्ञानस्य संरक्षणं, संवर्धनं, प्रसारणं च विशेषतया कृतम्। तीर्थंकर भगवतः महावीरस्य उपदिष्टं मूल प्रवचनं प्राकृत भाषायाम् आगम साहित्य रूपेण संरक्षितम् अस्ति। द्वादशांगानि उपांगानि छेदसूत्राणि मूलसूत्राणि प्रकीर्ण ग्रंथाश्च जैनागम परंपरायाः विशालतमा गांभीर्यं च प्रकाशयन्ति। जैन साहित्यस्य वैशिष्ट्यम् एतावता एव न समागतम्, अपितु प्राकृत भाषायाः अनन्तरं जैनाचार्यैः संस्कृत भाषायामपि विपुलं साहित्यं निर्मितम्। महाकाव्येषु, खंडकाव्येषु, संधानकाव्येषु, दूतकाव्येषु, गद्यकाव्येषु, चंपूकाव्येषु, नाटकेषु च जैन कवीनां प्रतिभा स्वकीयम् अद्वितीयं वैभवं प्रदर्शयति। धर्मदर्शनयोः प्रतिपादनाय रचिताः ग्रन्थाः कालान्तरे काव्यशास्त्रस्य, व्याकरणस्य, न्यायस्य, अलङ्कारस्य, छन्दसः, कोशस्य च विकासेऽपि महत्वपूर्ण योगदानं कृतवन्तः। जैनाचार्याणां योगदानं धर्मदर्शन साहित्योऽपि सीमितमपि नास्ति। गणिते, ज्योतिषे, आयुर्वेदे, व्याकरणे, कोशशास्त्रे, छन्दशास्त्रे, नीतिशास्त्रे, नाट्यशास्त्रे, वास्तुविद्यायां च तैः बहवः ग्रन्थाः प्रणीताः। अतः जैन साहित्यं केवल धार्मिक साहित्य रूपेण परिगणितुं न शक्यते। वस्तुतः तत् भारतीय ज्ञान परंपरायाः बहुविषयकं, बहुआयामी गंभीरं च स्वरूपं प्रकाशयति। अद्यत्वेपि जैन संस्कृत साहित्यस्य बहवो ग्रन्थाः अप्रकाशिताः, अल्पज्ञाताः तथा ग्रन्थागारेषु पाण्डुलिपिरूपेण इदानीं सुरक्षिताः सन्ति। तेषां सम्यक् अनुसन्धानं, वैज्ञानिक संपादनं, संरक्षणं, प्रकाशनं च न केवलं जैन समाजस्य अपितु समग्र भारतीय ज्ञान परंपरायाः महत्वपूर्णं दायित्वम् अस्ति। यतः यावत् अप्रकाशिताः ग्रन्थाः प्रकाशं न यान्ति, तावत् भारतीय वाङ्मयस्य पूर्ण स्वरूपं दर्शनं न संभवति। अत्र प्रस्तुत लेखे जैनागम साहित्यस्य, संस्कृत साहित्यस्य, दार्शनिक साहित्यस्य संक्षिप्त अवलोकनं विधीयते। अस्य प्रयोजनं केवलं ग्रन्थानां नामोल्लेखः न, अपितु भारतीय ज्ञान परंपरायां जैनाचार्याणां बहुआयामी योगदानस्य परिचयः, तस्य महत्त्वस्य प्रकाशनं तथा च अप्रकाशित ज्ञान संपदः अनुसंधानाय प्रेरणा प्रदानं च अस्ति। जैन साहित्यं वस्तुतः एकः अक्षय ज्ञानकोशः अस्ति, यत्र अध्यात्मस्य गांभीर्यं, दार्शनिक तार्किकता, काव्यस्य सौंदर्यं, विज्ञानस्य जिज्ञासा, भाषायाः वैदग्ध्यं, जीवनस्य नैतिक दृष्टि समन्वित रूपेण दृश्यते।
अतः अस्य अध्ययनं केवलम् अतीतस्य परिचयाय न, अपि तु वर्तमानस्य बौद्धिक समृद्धे भविष्यस्य ज्ञान निर्माणाय च अत्यन्तम् उपयोगी अस्ति। अत्र हम संक्षेपेण किंचित नामोल्लेखं मात्रम् अत्र करोमि। प्रायशः सर्वे कथयन्ति तथा च मान्यता अपि वर्तते यत् जैन दर्शनं नास्तिक दर्शनम् अस्ति, किन्तु जैन दार्शनिकाः इदं न स्वीक्रियते। ते मन्यन्ते कि जैन दर्शनम् एकम् आस्तिकं दर्शनं वर्तते। दर्शनान्तरेषु जैन दर्शनं नास्तिकम् इति प्रतिपादितम् अस्ति एव। तस्य च कारणं वेदानां प्रामाण्यस्य स्वीकाराभावः एव। किन्तु एतद्विषये नास्तिक इति शब्दो न युज्यते, यतोहि अस्ति नास्ति दिष्टं मतिः इत्यानुसारं नास्ति दिष्टम् इति मतिर्यस्य स नास्तिक इत्येव अर्थः। शब्दोऽयं तदेव कथयति। तदनुसारं च परलोक सत्तां स्वीकुर्वन्तः आस्तिकाः तद् अस्वीकारिणश्च नास्तिकाः इति वक्तुं युज्यते। अतएव जैन दर्शनं तु परलोक सत्ताम् आत्मतत्त्वं च स्वीकुरुते। अतः जैन दर्शनं नास्तिकम् इति कथनं न युक्तम्, अपितु आस्तिकं जैन दर्शनम् इत्येवं साधीव। अतएव अवैदिक दर्शनम् इति वक्तुं शक्यते। अतः नास्तिक दर्शनं जैन दर्शनं नास्तिकम् अस्ति इति मान्यता न समीचीना वर्तते। जैनागमः संपूर्ण जैनागमः विषयादृष्ट्या चतुर्षु अनियोगेषु विभक्ताः सन्ति। प्रथमानियोगः, अस्मिन् अनियोगे महापुरुषाणां चरित्र संबंधी ग्रंथाः पुराणानि कथाश्च सम्मिलितानि सन्ति। द्वितीयः अस्ति कर्णानियोगः। कर्णानियोगस्य अंतर्गते लोकालोक विभागस्य चतुर्गति स्वरूपस्य भूगोलस्य खगोलस्य गणितस्य गुणस्थानानां कर्म सिद्धान्तस्य च प्रतिपादकाः सिद्धांत ग्रंथाः सम्मिलिताः सन्ति। तृतीयमस्ति चरणानियोगः। अस्मिन् चरणानियोगे श्रमणानां श्रावकानां च आचार संबंधिनः आचारस्य प्रतिपादका ग्रंथाः सम्मिलिताः सन्ति। चतुर्थमस्ति द्रव्यानियोगः। अत्र जीवाजीवादि तत्त्वानां जीवपुद्गलादि द्रव्याणां षड्द्रव्याणाम् अध्यात्म प्रधानानां विषयाणां च प्रतिपादकाः तत्त्वज्ञान प्रधाना दार्शनिकाः तथा आध्यात्मिकाश्च ग्रंथाः समाविष्टाः सन्ति। तीर्थंकर भगवतो महावीरस्य मूल प्रवचनं प्राकृत भाषायाम् आगम साहित्ये मध्ये संकलितम् अस्ति। अतः अत्र नामोल्लेखः मात्र अर्थ वर्तते, अहं तत्र न वचामि। संस्कृत साहित्ये किम् अस्ति इति अहं वक्तुम् इच्छामि। जैन संस्कृत साहित्ये किं वा अस्ति इति बहवो विद्वांसः पृच्छन्ति। यद्यपि एषः प्रश्नो अज्ञानमूलकः। जैन संस्कृत साहित्ये किं नास्ति इति आधिकारिकतया प्रतिप्रश्नं कर्तुं विदुषां सामर्थ्यमेव नास्ति। अतएव जैन दर्शन साहित्यस्य एतादृशी स्थिति विवर्तते। जैन संस्कृत साहित्यस्य अध्ययनेन ज्ञायते यत् संस्कृत वाङ्मये तस्य स्थानम् अति विशिष्टम् अस्ति। संस्कृत साहित्यस्य काय संवर्धने जैन परंपरायाः अति विशिष्ट योगदानम् अस्ति। जैनाचार्यैरपि समस्ताभिः प्राचीन भाषाभिः सह संस्कृत भाषायां विशालं साहित्यं निर्माय संस्कृत भारत्याः विकासे अद्वितीयं योगदानं प्रदत्तम्। संस्कृत भाषायां परिनिबद्धस्य जैन साहित्यस्य प्राचुर्यं परिवर्ति। जैनाचार्यैः धर्मदर्शनातिरिक्तं काव्यकोश छंदोलंकार ज्योतिष आयुर्वेद मुद्राशास्त्र व्याकरण नाट्यशास्त्र नीतिशास्त्र आचार्यशास्त्र वास्तुकला प्रभृतीन् विषयान् आश्रित्य समस्तासु विधासु श्रेष्ठतमाः ग्रंथाः विपुल ग्रंथाः रचिताः। अत्र समस्तासु विधासु केवल काव्य विधायां विशेष रूपेण महाकाव्यं संधान काव्यं एकार्थ काव्यं दूत काव्यं खंड काव्यं सूक्ति काव्यं गद्य काव्यं चंपू काव्यं नाट्य विधानं च इत्येषां प्रमुख ग्रंथानां नामोल्लेख मात्र संक्षेपेण कर्तुं यहाँ अत्र इच्छामि। महाकाव्यशाचार्य रविशेण कृतं पद्मचरितं, जटासिंह नंदिना निर्मितं वारांगचरितं, वीरनंदी कृत
चंद्रप्रभ चरितम, अज्ञात कर्तिकम, वर्धमान चरित्रम, महाकवि रसकृतम, शांतिनाथ चरितम, महासेन कृतम, प्रद्युम्न चरितम, आचार्य वादिराज कृतम, पार्श्वनाथ चरितम, आचार्य हेमचंद्र प्रणीतम, कुमारपाल चरितम नामकम, द्वाश्रय महाकाव्यम, महाकवि हरिश्चंद्र प्रणीतम, धर्म शर्माभ्युदय महाकाव्यम, महाकवि बागभट्ट प्रणीतम, नेमि निर्माण महाकाव्यम इत्यादि काव्यानि सन्ति। संधान काव्येषु महाकवि धनंजय से द्विसंधान महाकाव्यम संधान विधायां प्रथमं जैन महाकाव्यम अस्ति। एकार्थ काव्येषु वादिदेव सूरीकृतं छत्र चूड़ामणि नामकं काव्यम अतीव लोकप्रियम अस्ति। संदेश काव्येषु अर्थात दूत काव्येषु आचार्य जिनसेन प्रणीतम पार्श्वाभ्युदय काव्यम कवि विक्रम रचितम नेमि दूत काव्यम प्रमुख काव्यम अस्ति। गद्यम कविनाम निकषम वदन्ति इत्युक्ति न्यायेन गद्य काव्य निर्माणे कविनाम अद्वितीयमयी प्रतिभा दृश्यते। संस्कृत साहित्ये यद्यपि कादम्बर्यादीनि गद्य काव्यानि सुप्रसिद्धान्येव तथापि नाति प्रसिद्धानां बहूनां गद्य काव्यानां परिशीलनम् आवश्यकम्। गद्य काव्येषु जैन कविभिः प्रणीतानि गद्य काव्यानि गद्य परंपराया अतिश्रेष्ठां परंपरां प्रतिनिधयन्ति। एतेषु नवम शताब्द्याम् आचार्येण वादी सूरि सिंह प्रणीतां गद्य चिंतामणि नामधेयम् अत्युत्कृष्टं गद्य काव्यम् अस्ति। तथैव एकादश शताब्द्यां समुत्पन्नेन महाकविना धनपालेन विरचितं तिलक मंजरी नामकं काव्यम् उत्कृष्टं काव्यं वर्तते। चंपू काव्येषु महाकविना सोमदेव सूरिणा प्रणीता यशस्तिलक चंपू महाकाव्यम, महाकवि हरिश्चंद्र कृतं जीवनधर चंपू काव्यम इत्यादि काव्यानि सन्ति। संस्कृत नाट्य साहित्यस्य विकासेपि जैनाचार्यैः महत्वपूर्ण योगदानं कृतम्। एतेषु प्रमुख रूपेण श्रीलंकाचार्येण प्रणीतं विबुधानंद नामकं नाटकं प्रसिद्धम् अस्ति। महाकविना रामचंद्रेण प्रायो नव संख्याकानां संस्कृत जैन रूपकाणां रचना कृता। एवं प्रकारेण जैनाचार्यैः संस्कृत साहित्यस्य विकासे महत्वपूर्ण योगदानं दत्तम्। अत्र दर्शन साहित्ये किं च योगदानं तैः कृतम् इत्यपि अत्र सूची वर्तते, किन्तु अहम् अत्र कालाभावात् अत्र तस्य उल्लेखः न करोमि। समग्र विवेचनात् ज्ञायते यत् जैन साहित्यं भारतीय ज्ञान परंपरायाः समृद्धतमेषु प्रवाहेषु एकम् अस्ति। अस्य वैशिष्ट्यं केवलं प्राचीनत्वे निहितं नास्ति, अपितु तस्य निरंतर विकासे बहुविषयकत्वे तत्वचिन्तनस्य गंभीरे च वर्तते। जैनाचार्याणां कृतित्वं भारतीय बौद्धिक परंपरायाः व्यापकता, संवादनशीलता, अनुसंधानपरता च प्रकाशयति। विशेषतः अनेकांत दृष्टिः भिन्नमतानां समन्वयस्य सहिष्णुतायाश्च महत्वपूर्णं दर्शनं ददाति। अद्यापि बहवो जैन ग्रंथाः अप्रकाशिताः, पाण्डुलिपिरूपेण सुरक्षिताः। अतस्तेषाम् अन्वेषणं, संपादनं, संरक्षणं, प्रकाशनं च न केवलं जैन परंपरायाः अपितु समग्र भारतीय ज्ञान संपदा संरक्षणाय आवश्यकम्। जैन साहित्यस्य पुनरन्वेषणं भारतीय वाङ्मयस्य बहवो अज्ञाता पक्षाः प्रकाशं यास्यन्ति। अतः जैन साहित्याध्ययनम् अतीतस्य पुनराविष्कारमात्रं न अपितु भारतीय ज्ञान परंपराया भावी स्वरूपस्य सुदृढीकरणम् अस्ति। अंततः वक्तुं शक्यते यत् जैन साहित्यं भारतीय ज्ञान परंपरायाः न केवलं महत्वपूर्णम् अंगम् अपितु तस्य बहुविधतां, गांभीर्यं, वैज्ञानिक दृष्टिम्, आध्यात्मिकतां च प्रकाशयन् अमूल्यः ज्ञाननिधिः अस्ति। अस्य समग्र अध्ययनं, संरक्षणं, संपादनं, प्रकाशनं च वर्तमान पीढ़या कर्तव्यम्, तथा च भविष्यत् पीढ़ीनां प्रति अस्माकं महत्वपूर्णं दायित्वम् अस्ति। अतो हि यत्र जिज्ञासा तत्र अनुसंधानम्, यत्र अनुसंधानं तत्र नूतन ज्ञानस्य संभावना। जैन संस्कृत साहित्यस्य विशाल सागरे तु अद्यापि बहवः ज्ञान रत्न समूह अन्वेषणस्य प्रतीक्षां कुर्वन्ति। अतः जैन साहित्यस्य पुनरन्वेषणं न केवलम् अतीतस्य पुनरुद्धारः अपितु भारतस्य ज्ञान भविष्यस्य पुनर्निर्माणम् अपि अस्ति। अन्ते
पुनरपि अहं कुलपति महोदयस्य सम्मुखे निवेदयामि। राष्ट्रीय संस्कृत विश्वविद्यालय राष्ट्रीय संस्कृत विश्वविद्यालय सम्पूर्णमस्ति, किन्तु किंचित न्यूनता दृश्यते। अत्र जैन दर्शन विभागः नास्ति, तथा च प्राकृत भाषा विभागः नास्ति। अतः अत्र उत्कर्ष महोत्सवे मम प्रस्तावः अस्ति यत् अत्र जैन दर्शन विभागः प्राकृत विभागस्य अवश्यं भवेत् इति उक्त्वा अहं विरमामि। धन्यवादः। आचार्येभ्यो भूयो भूयो धन्यवादाः वितीर्यन्ते। इदानीम् अहं